यांते चक्रुरामे पात्रे यां चक्रुर्मीक्षधान्यके आमे मांसे कृत्यां यां चक्रू पुनः प्रतिहरामिताम् यांते चक्रुरुक्वाका वजे वायां कुरीरिणी अव्यां ते कृत्यां यां चक्रू पुनः प्रतिहरामिताम् यांते चक्रुरेक्षपे पशूनामुभयादति गर्दपे कृत्यां यां चक्रू पुनः प्रतिहरामिताम् यांते चक्रुर्मूलायां वल्गं वनराच्यां क्षेत्रे कृत्यां यां चक्रू पुनः प्रतिहरामिताम् यांते चक्रुर्गार्हपत्ये पूर्वाग्नावुदुच्चितः शालायां कृत्यां यां चक्रू पुनः प्रतिहरामिताम् यांते चक्रुसभायां यां चक्रुरधिदेवते अक्षेषु कृत्यां यां चक्रू पुनः प्रतिहरामिताम् यांते चक्रुसेनायां यां चक्रुरिश्वायुधे दुन्दुभौ कृत्यां यां चक्रू पुनः प्रतिहरामिताम् यांते कृत्यां कूपे वदतु श्मशाने वा निच्छग्नु सद्मनि कृत्यां यां चक्रू पुनः प्रतिहरामिताम् यांते चक्रुपुरुषास्ते अग्नौ शङ्खसुखे च यां म्रोकं निर्दाहं क्रव्यादं पुनः प्रतिहरामिताम् अफर्तनाजभारैना तां पथेतः प्रहिन्मसि अधीरो मर्याधीरेभ्य संजभारा चित्त्या यश्चाकारणशशा कर्तु शस्त्रे पद्मङ्गुरीं चकार भद्रमस्मभ्यम्बगो भगच्छद्भ्यः कृत्यां कृतं वल्गीनं मूलीनं शपथेपेयम् इन्द्रस्तं हन्तु महता बधेनाग्निर्विद्युत्वस्तया यांते चक्रुरामे पात्रे यां चक्रुर्मीक्षधान्यके आमे मांसे कृत्यां यां चक्रू पुनः प्रतिहरामिताम् यांते चक्रुरुक्वाका वजे वायां कुरीरिणी अव्यां ते कृत्यां यां चक्रू पुनः प्रतिहरामिताम् यांते चक्रुरेक्षपे पशूनामुभयादति गर्दपे कृत्यां यां चक्रू पुनः प्रतिहरामिताम् यांते चक्रुर्मूलायां वल्गं वनराच्यां क्षेत्रे कृत्यां यां चक्रू पुनः प्रतिहरामिताम् यांते चक्रुर्गार्हपत्ये पूर्वाग्नावुदुच्चितः शालायां कृत्यां यां चक्रू पुनः प्रतिहरामिताम् यांते चक्रुसभायां यां चक्रुरधिदेवते अक्षेषु कृत्यां यां चक्रू पुनः प्रतिहरामिताम् यांते चक्रुसेनायां यां चक्रुरिश्वायुधे दुन्दुभौ कृत्यां यां चक्रू पुनः प्रतिहरामिताम् यांते कृत्यां कूपे वदतु श्मशाने वा निच्छग्नु सद्मनि कृत्यां यां चक्रू पुनः प्रतिहरामिताम् यांते चक्रुपुरुषास्ते अग्नौ शङ्खसुखे च यां म्रोकं निर्दाहं क्रव्यादं पुनः प्रतिहरामिताम् अफर्तनाजभारैना तां पथेतः प्रहिन्मसि अधीरो मर्याधीरेभ्य संजभारा चित्त्या यश्चाकारणशशा कर्तु शस्त्रे पद्मङ्गुरीं चकार भद्रमस्मभ्यम्बगो भगच्छद्भ्यः कृत्यां कृतं वल्गीनं मूलीनं शपथेपेयम् इन्द्रस्तं हन्तु महता बधेनाग्निर्विद्युत्वस्तया यांते चक्रुरामे पात्रे यां चक्रुर्मीक्षधान्यके आमे मांसे कृत्यां यां चक्रू पुनः प्रतिहरामिताम् यांते चक्रुरुक्वाका वजे वायां कुरीरिणी अव्यां ते कृत्यां यां चक्रू पुनः प्रतिहरामिताम् यांते चक्रुरेक्षपे पशूनामुभयादति गर्दपे कृत्यां यां चक्रू पुनः प्रतिहरामिताम् यांते चक्रुर्मूलायां वल्गं वनराच्यां क्षेत्रे कृत्यां यां चक्रू पुनः प्रतिहरामिताम् यांते चक्रुर्गार्हपत्ये पूर्वाग्नावुदुच्चितः शालायां कृत्यां यां चक्रू पुनः प्रतिहरामिताम् यांते चक्रुसभायां यां चक्रुरधिदेवते अक्षेषु कृत्यां यां चक्रू पुनः प्रतिहरामिताम् यांते चक्रुसेनायां यां चक्रुरिश्वायुधे दुन्दुभौ कृत्यां यां चक्रू पुनः प्रतिहरामिताम् यांते कृत्यां कूपे वदतु श्मशाने वा निच्छग्नु सद्मनि कृत्यां यां चक्रू पुनः प्रतिहरामिताम् यांते चक्रुपुरुषास्ते अग्नौ शङ्खसुखे च यां म्रोकं निर्दाहं क्रव्यादं पुनः प्रतिहरामिताम् अफर्तनाजभारैना तां पथेतः प्रहिन्मसि अधीरो मर्याधीरेभ्य संजभारा चित्त्या
यश्चाकारणशशा कर्तु सश्रे पद्मंगुरीं चकार भद्रमस्मम्यम्बगो भगच्छद्भ्यः कृत्यां कृतं वल्गीनं मूलीनं शपथेपेयम् इंद्रस्तं हन्तु महता बधेनाग्निर्विद्युत्वस्तया यान्ते चक्रुरामे पात्रे यां चक्रुर्मीक्षधान्यके आमे मांसे कृत्यां यां चक्रू पुनः प्रतिहरामि ताम् यान्ते चक्रुरुक्वाका वजे वायां कुरीरिणी अव्यां ते कृत्यां यां चक्रू पुनः प्रतिहरामि ताम् यान्ते चक्रुरेक्षपे पशूनामुभयादति गर्दपे कृत्यां यां चक्रू पुनः प्रतिहरामि ताम् यान्ते चक्रुर्मूलायां वल्गं वनराच्यां क्षेत्रे कृत्यां यां चक्रू पुनः प्रतिहरामि ताम् यान्ते चक्रुर्गार्हपत्ये पूर्वाग्नावुदुच्चितः शालायां कृत्यां यां चक्रू पुनः प्रतिहरामि ताम् यान्ते चक्रुसभायां यां चक्रुरधिदेवते अक्षेषु कृत्यां यां चक्रू पुनः प्रतिहरामि ताम् यान्ते चक्रुसेनायां यां चक्रुरिश्वायुधे दुन्दुभौ कृत्यां यां चक्रू पुनः प्रतिहरामि ताम् यान्ते कृत्यां कूपे वदतु श्मशाने वा निच्छग्नु सद्मनि कृत्यां यां चक्रू पुनः प्रतिहरामि ताम् यान्ते चक्रुपुरुषास्ते अग्नौ शङ्खसुखे च यां म्रोकं निर्दाहं क्रव्यादं पुनः प्रतिहरामि ताम् अफर्तनाजभारैना तां पथेतः प्रहिन्मसि अधीरो मर्याधीरेभ्य संजभारा चित्त्या यश्चाकारणशशा कर्तु सश्रे पद्मंगुरीं चकार भद्रमस्मम्यम्बगो भगच्छद्भ्यः कृत्यां कृतं वल्गीनं मूलीनं शपथेपेयम् इंद्रस्तं हन्तु महता बधेनाग्निर्विद्युत्वस्तया यान्ते चक्रुरामे पात्रे यां चक्रुर्मीक्षधान्यके आमे मांसे कृत्यां यां चक्रू पुनः प्रतिहरामि ताम् यान्ते चक्रुरुक्वाका वजे वायां कुरीरिणी अव्यां ते कृत्यां यां चक्रू पुनः प्रतिहरामि ताम् यान्ते चक्रुरेक्षपे पशूनामुभयादति गर्दपे कृत्यां यां चक्रू पुनः प्रतिहरामि ताम् यान्ते चक्रुर्मूलायां वल्गं वनराच्यां क्षेत्रे कृत्यां यां चक्रू पुनः प्रतिहरामि ताम् यान्ते चक्रुर्गार्हपत्ये पूर्वाग्नावुदुच्चितः शालायां कृत्यां यां चक्रू पुनः प्रतिहरामि ताम् यान्ते चक्रुसभायां यां चक्रुरधिदेवते अक्षेषु कृत्यां यां चक्रू पुनः प्रतिहरामि ताम् यान्ते चक्रुसेनायां यां चक्रुरिश्वायुधे दुन्दुभौ कृत्यां यां चक्रू पुनः प्रतिहरामि ताम् यान्ते कृत्यां कूपे वदतु श्मशाने वा निच्छग्नु सद्मनि कृत्यां यां चक्रू पुनः प्रतिहरामि ताम् यान्ते चक्रुपुरुषास्ते अग्नौ शङ्खसुखे च यां म्रोकं निर्दाहं क्रव्यादं पुनः प्रतिहरामि ताम् अफर्तनाजभारैना तां पथेतः प्रहिन्मसि अधीरो मर्याधीरेभ्य संजभारा चित्त्या यश्चाकारणशशा कर्तु सश्रे पद्मंगुरीं चकार भद्रमस्मम्यम्बगो भगच्छद्भ्यः कृत्यां कृतं वल्गीनं मूलीनं शपथेपेयम् इंद्रस्तं हन्तु महता बधेनाग्निर्विद्युत्वस्तया यान्ते चक्रुरामे पात्रे यां चक्रुर्मीक्षधान्यके आमे मांसे कृत्यां यां चक्रू पुनः प्रतिहरामि ताम् यान्ते चक्रुरुक्वाका वजे वायां कुरीरिणी अव्यां ते कृत्यां यां चक्रू पुनः प्रतिहरामि ताम् यान्ते चक्रुरेक्षपे पशूनामुभयादति गर्दपे कृत्यां यां चक्रू पुनः प्रतिहरामि ताम् यान्ते चक्रुर्मूलायां वल्गं वनराच्यां क्षेत्रे कृत्यां यां चक्रू पुनः प्रतिहरामि ताम् यान्ते चक्रुर्गार्हपत्ये पूर्वाग्नावुदुच्चितः शालायां कृत्यां यां चक्रू पुनः प्रतिहरामि ताम् यान्ते चक्रुसभायां यां चक्रुरधिदेवते अक्षेषु कृत्यां यां चक्रू पुनः प्रतिहरामि ताम् यान्ते चक्रुसेनायां यां चक्रुरिश्वायुधे दुन्दुभौ कृत्यां यां चक्रू पुनः प्रतिहरामि ताम् यान्ते कृत्यां कूपे वदतु श्मशाने वा निच्छग्नु सद्मनि कृत्यां यां चक्रू पुनः प्रतिहरामि ताम्
यांते चक्रु पुरुषास्ते अग्नौ शङ्खसुखे च यां म्रोकं निर्दाहं क्रव्यादं पुनः प्रतिहरामिताम् अफर्तनाजभारेण तां पचेतः प्रहिन्मसि अधीरो मर्याधीरेभ्य संजभारा चित्त्या यश्चाकारणशशा कर्तु शस्त्रे पद्मङ्गुरीं चकार भद्रमस्मम्यम्बगो भगच्छद्भ्यः कृत्यां कृतं वल्गीनं मूलीनं शपथेपेयम् इंद्रस्तं हन्तु महता बधेनाग्निर्विद्यत्वस्तया यान्ते चक्रुरामे पात्रे यां चक्रुर्मीक्षधान्यके आमे मांसे कृत्यां यां चक्रु पुनः प्रतिहरामि ताम् यान्ते चक्रुरुक्वाका वजे वायां कुरीरिणी अव्यां ते कृत्यां यां चक्रु पुनः प्रतिहरामि ताम् यान्ते चक्रुरेक्षपे पशूनामुभयादति गर्दपे कृत्यां यां चक्रु पुनः प्रतिहरामि ताम् यान्ते चक्रुर्मूलायां वल्गं वनराच्यां क्षेत्रे कृत्यां यां चक्रु पुनः प्रतिहरामि ताम् यान्ते चक्रुर्गार्हपत्ये पूर्वाग्नावुदुच्चितः शालायां कृत्यां यां चक्रु पुनः प्रतिहरामि ताम् यान्ते चक्रुसभायां यां चक्रुरधिदेवते अक्षेषु कृत्यां यां चक्रु पुनः प्रतिहरामि ताम् यान्ते चक्रुसेनायां यां चक्रुरिश्वायुधे दुन्दुभौ कृत्यां यां चक्रु पुनः प्रतिहरामि ताम् यान्ते कृत्यां कूपे वदतु श्मशाने वा निच्छग्नु सद्मनि कृत्यां यां चक्रु पुनः प्रतिहरामि ताम् यान्ते चक्रुपुरुषास्ते अग्नौ शङ्खसुखे च यां म्रोकं निर्दाहं क्रव्यादं पुनः प्रतिहरामि ताम् अफर्तनाजभारेण तां पचेतः प्रहिन्मसि अधीरो मर्याधीरेभ्य संजभारा चित्त्या यश्चाकारणशशा कर्तु शस्त्रे पद्मङ्गुरीं चकार भद्रमस्मम्यम्बगो भगच्छद्भ्यः कृत्यां कृतं वल्गीनं मूलीनं शपथेपेयम् इंद्रस्तं हन्तु महता बधेनाग्निर्विद्यत्वस्तया यान्ते चक्रुरामे पात्रे यां चक्रुर्मीक्षधान्यके आमे मांसे कृत्यां यां चक्रु पुनः प्रतिहरामि ताम् यान्ते चक्रुरुक्वाका वजे वायां कुरीरिणी अव्यां ते कृत्यां यां चक्रु पुनः प्रतिहरामि ताम् यान्ते चक्रुरेक्षपे पशूनामुभयादति गर्दपे कृत्यां यां चक्रु पुनः प्रतिहरामि ताम् यान्ते चक्रुर्मूलायां वल्गं वनराच्यां क्षेत्रे कृत्यां यां चक्रु पुनः प्रतिहरामि ताम् यान्ते चक्रुर्गार्हपत्ये पूर्वाग्नावुदुच्चितः शालायां कृत्यां यां चक्रु पुनः प्रतिहरामि ताम् यान्ते चक्रुसभायां यां चक्रुरधिदेवते अक्षेषु कृत्यां यां चक्रु पुनः प्रतिहरामि ताम् यान्ते चक्रुसेनायां यां चक्रुरिश्वायुधे दुन्दुभौ कृत्यां यां चक्रु पुनः प्रतिहरामि ताम् यान्ते कृत्यां कूपे वदतु श्मशाने वा निच्छग्नु सद्मनि कृत्यां यां चक्रु पुनः प्रतिहरामि ताम् यान्ते चक्रुपुरुषास्ते अग्नौ शङ्खसुखे च यां म्रोकं निर्दाहं क्रव्यादं पुनः प्रतिहरामि ताम् अफर्तनाजभारेण तां पचेतः प्रहिन्मसि अधीरो मर्याधीरेभ्य संजभारा चित्त्या यश्चाकारणशशा कर्तु शस्त्रे पद्मङ्गुरीं चकार भद्रमस्मम्यम्बगो भगच्छद्भ्यः कृत्यां कृतं वल्गीनं मूलीनं शपथेपेयम् इंद्रस्तं हन्तु महता बधेनाग्निर्विद्यत्वस्तया यान्ते चक्रुरामे पात्रे यां चक्रुर्मीक्षधान्यके आमे मांसे कृत्यां यां चक्रु पुनः प्रतिहरामि ताम् यान्ते चक्रुरुक्वाका वजे वायां कुरीरिणी अव्यां ते कृत्यां यां चक्रु पुनः प्रतिहरामि ताम् यान्ते चक्रुरेक्षपे पशूनामुभयादति गर्दपे कृत्यां यां चक्रु पुनः प्रतिहरामि ताम् यान्ते चक्रुर्मूलायां वल्गं वनराच्यां क्षेत्रे कृत्यां यां चक्रु पुनः प्रतिहरामि ताम् यान्ते चक्रुर्गार्हपत्ये पूर्वाग्नावुदुच्चितः शालायां कृत्यां यां चक्रु पुनः प्रतिहरामि ताम् यान्ते चक्रुसभायां यां चक्रुरधिदेवते अक्षेषु कृत्यां यां चक्रु
पुनः प्रतिहरामिताम् यान्ते चक्रुसेनायां यां चक्रुरिश्वायुधे दुन्दुभौ कृत्यां यां चक्रू पुनः प्रतिहरामिताम् यान्ते कृत्यां कुपे वदतु श्मशाने वा निच्छग्नु सद्मनि कृत्यां यां चक्रू पुनः प्रतिहरामिताम् यान्ते चक्रुपुरुषास्ते अग्नौ शङ्खसुखे च यां म्रोकं निर्दाहं क्रव्यादं पुनः प्रतिहरामिताम् अफर्तनाजभारैना तां पथेतः प्रहिन्मसि अधीरो मर्याधीरेभ्य संजभारा चित्त्या यश्चाकारणशशा कर्तु शस्त्रे पद्मङ्गुरीं चकार भद्रमस्मभ्यम्बगो भगच्चद्भ्यः कृत्यां कृतं वल्गीनं मूलीनं शपथेपेयम् इन्द्रस्तं हन्तु महता बधेनाग्निर्विद्यत्वस्तया यान्ते चक्रुरामे पात्रे यां चक्रुर्मीक्षधान्यके आमे मांसे कृत्यां यां चक्रू पुनः प्रतिहरामिताम् यान्ते चक्रुरुक्वाका वजे वायां कुरीरिणी अव्यां ते कृत्यां यां चक्रू पुनः प्रतिहरामिताम् यान्ते चक्रुरेक्षपे पशूनामुभयादति गर्दपे कृत्यां यां चक्रू पुनः प्रतिहरामिताम् यान्ते चक्रुर्मूलायां वल्गं वनराच्यां क्षेत्रे कृत्यां यां चक्रू पुनः प्रतिहरामिताम् यान्ते चक्रुर्गार्हपत्ये पूर्वाग्नावुदुच्चितः शालायां कृत्यां यां चक्रू पुनः प्रतिहरामिताम् यान्ते चक्रुसभायां यां चक्रुरधिदेवते अक्षेषु कृत्यां यां चक्रू पुनः प्रतिहरामिताम् यान्ते चक्रुसेनायां यां चक्रुरिश्वायुधे दुन्दुभौ कृत्यां यां चक्रू पुनः प्रतिहरामिताम् यान्ते कृत्यां कुपे वदतु श्मशाने वा निच्छग्नु सद्मनि कृत्यां यां चक्रू पुनः प्रतिहरामिताम् यान्ते चक्रुपुरुषास्ते अग्नौ शङ्खसुखे च यां म्रोकं निर्दाहं क्रव्यादं पुनः प्रतिहरामिताम् अफर्तनाजभारैना तां पथेतः प्रहिन्मसि अधीरो मर्याधीरेभ्य संजभारा चित्त्या यश्चाकारणशशा कर्तु शस्त्रे पद्मङ्गुरीं चकार भद्रमस्मभ्यम्बगो भगच्चद्भ्यः कृत्यां कृतं वल्गीनं मूलीनं शपथेपेयम् इन्द्रस्तं हन्तु महता बधेनाग्निर्विद्यत्वस्तया यान्ते चक्रुरामे पात्रे यां चक्रुर्मीक्षधान्यके आमे मांसे कृत्यां यां चक्रू पुनः प्रतिहरामिताम् यान्ते चक्रुरुक्वाका वजे वायां कुरीरिणी अव्यां ते कृत्यां यां चक्रू पुनः प्रतिहरामिताम् यान्ते चक्रुरेक्षपे पशूनामुभयादति गर्दपे कृत्यां यां चक्रू पुनः प्रतिहरामिताम् यान्ते चक्रुर्मूलायां वल्गं वनराच्यां क्षेत्रे कृत्यां यां चक्रू पुनः प्रतिहरामिताम् यान्ते चक्रुर्गार्हपत्ये पूर्वाग्नावुदुच्चितः शालायां कृत्यां यां चक्रू पुनः प्रतिहरामिताम् यान्ते चक्रुसभायां यां चक्रुरधिदेवते अक्षेषु कृत्यां यां चक्रू पुनः प्रतिहरामिताम् यान्ते चक्रुसेनायां यां चक्रुरिश्वायुधे दुन्दुभौ कृत्यां यां चक्रू पुनः प्रतिहरामिताम् यान्ते कृत्यां कुपे वदतु श्मशाने वा निच्छग्नु सद्मनि कृत्यां यां चक्रू पुनः प्रतिहरामिताम् यान्ते चक्रुपुरुषास्ते अग्नौ शङ्खसुखे च यां म्रोकं निर्दाहं क्रव्यादं पुनः प्रतिहरामिताम् अफर्तनाजभारैना तां पथेतः प्रहिन्मसि अधीरो मर्याधीरेभ्य संजभारा चित्त्या यश्चाकारणशशा कर्तु शस्त्रे पद्मङ्गुरीं चकार भद्रमस्मभ्यम्बगो भगच्चद्भ्यः कृत्यां कृतं वल्गीनं मूलीनं शपथेपेयम् इन्द्रस्तं हन्तु महता बधेनाग्निर्विद्यत्वस्तया